नमस्कारः। नमस्कारः। नमस्ते। आरभामः। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि तस्मादेकेन मनसा भगवान् सात्वतां पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा इति पञ्चदशः श्लोकः। सः एकाग्रीकृत्य अस्माभिः श्रोतव्यः, अर्थात् भगवतः कथा अस्माभिः श्रोतव्या, कीर्तितव्यः, भगवतः विषये कीर्तनं कर्तव्यं, ध्येयः तद्विषयकध्यानं मानसं ध्यानं कर्तव्यम्, एवं पूज्यः भगवद्विषयिणी पूजा कर्तव्या। एतत्तु एकस्मिन् दिवसे वा दिवसद्वये वा न क्रियते, किन्तु नित्यदा सर्वदा नित्यदा इत्यनयोः समानः अर्थः। यदनुध्यायिनो युक्ताः कर्मग्रन्थिनिबन्धनं छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिम्। भगवतः कथाश्रवणे सर्वोऽपि आसक्तिं प्रदर्शयेत् इति अस्मिन् श्लोके उच्यते। भगवतः कथारतिः सर्वेषु अपि अपेक्षिता। को न कुर्यात् कथारतिं, को वा पुरुषः भगवतः कथायां रतिं न कुर्यात्। रतिः प्रीतिः, भगवत् कथायां प्रीतिं को वा न कुर्यात्, सर्वोऽपि कुर्यादेव। कुतः? यतः भगवतः कथां श्रुत्वा तदनन्तरं भगवन्माहात्म्यस्य अनुध्यानं यः निरन्तरं करोति सः कर्मग्रन्थिबन्धनम् अपि जहाति। सर्वोऽपि जीवः किमर्थं प्रयतते? बन्धनिवृत्त्यर्थं खलु प्रयतते। बन्धनं नाम संसारबन्धः। संसारस्य बन्धः कथम् आगतः? कर्मणः बन्धनिमित्तं संसारबन्धः आगतः। कर्म इत्युक्ते पूर्वजन्मनि कृतं पुण्यं वा पापं वा कर्म। तादृशकर्मग्रन्थिः, ग्रन्थिः इत्युक्ते रज्जुसङ्घटनेन कृतः बन्धः। रज्जुसङ्घटनेन यः बन्धः कृतः तस्य निष्कासनम् अत्यन्तं क्लेशाय भवति। क्वचित् निष्कासनाय प्रयत्नः क्रियते चेत् तेनैव बन्धः पुनः दृढः भवति। निष्कासनाय प्रयत्नः, परन्तु बन्ध एव दृढः भवति। अतः कर्मणः यः ग्रन्थिरस्ति, बन्धः अस्ति, तस्य नितरां बन्धनम् अस्मासु वर्तते। निबन्धनं नाम नितरां बन्धनं, कर्मग्रन्थि नितरां बन्धनं यद्वर्तते तत् छिन्दन्ति, तस्य छेदनं कुर्वन्ति। के? कोविदाः। कोविदाः नाम ज्ञानिनः। ज्ञानिनः कर्मग्रन्थि निबन्धनं यद्वर्तते तस्य छेदनं कुर्वन्ति। केन? यदनुध्यायिनः युक्ताः। यस्य अनुध्यायिनः, भगवतः कथाविशेषस्य अनुध्यायिनः। कथायाः अनुध्यानं नाम निरन्तरं चिन्तनम्। अनुध्यानम् एकवारं भगवत्कथायाः अनुसन्धानं, तदनुसारेण इतोपि अधिकतया विचिन्त्य पुनः भगवत्कथायाः अनुसन्धानम्। एवम् अनु नाम पुनः पुनः इत्यर्थः। अनु तदनु तदनु इति अनुसृत्य पुनः पौनःपुन्येन अनुध्यानम्
ध्यायिनः भगवत्कथायाः अनन्तः एवं युक्तः योगशाः, योगो नाम भक्तियोगानिनः कर्मग्रन्थिनिबन्धनं, कर्मणः या ग्रन्थिः संसारबन्धरूपः तादृशग्रन्थेः नितरां बन्धनं नाम अतिशयितसंसारबन्धः तं छिन्दन्ति, नाशयन्ति। अतः तस्य कथारतिं, तस्य परमात्मनः कथायां रतिं प्रीतिं को वा न कुर्यात्, को वा पुरुषः न करोति। यः यः संसारबन्धात् विमोचनम् इच्छति सः सर्वोऽपि भगवतः कथारतिं करोत्येव। अतः भवन्तः वर्तन्ते भगवतः कथां दृष्टवन्तः खलु तेन अहं सन्तुष्टोऽस्मि इति सूत्राणि। सर्वो जीवः करोति, भवन्तः अपि कृतवन्तः, सन्तोषः इति वदति सः। यदनुध्यायिनः, यस्य अनुध्यायिनः, यदनुध्यायिनः इति षष्ठी तत्पुरुषः। अनुध्यायिनः इत्यत्र अनुध्यायन्तीति अनुध्यायिनः, ध्यायन्तीति ध्यायिनः। तत्र ध्यानं तेषां स्वरूपं, तेषां तु जन्म जातधर्मः इत्यभिप्राये ताच्छीलिक इनि प्रत्यये अनुध्यायिनः इति रूपं निष्पद्यते। अनुध्यायी, अनुध्यायिनौ, अनुध्यायिनः। युक्ताः, योगेन सहिताः युक्ताः। योगो नाम यम नियम आसन प्राणायाम प्रत्याहार ध्यान धारण समाधिरूप योगः। तादृश योगेन ये सहिताः भवन्ति ते युक्ताः इत्युच्यते, योगिनः इति। कर्मग्रन्थि निबन्धनं, कर्मणां ग्रन्थिः कर्मग्रन्थिः, कर्मग्रन्थ्या नितरां बन्धनं कर्मग्रन्थि निबन्धनम्, अथवा कर्मग्रन्थेः नितरां बन्धनं कर्मग्रन्थि निबन्धनं। ग्रन्थि शब्दः स्त्रीलिङ्गे वर्तते। छिन्दन्ति, चिदिर्द्वैदीकरणे इति धातोः लट् लकारे प्रथमपुरुषे बहुवचने रूपं। छिनत्ति इति एकवचनं। छिनत्ति, चिन्तः, छिन्दन्ति, छिनत्सि, चिन्तः, चिन्त, छिनद्मि, छिन्द्वः, छिन्नुमः इति भवति। कोविदाः, वित् नाम ज्ञानी, इति धातुः। कः नाम जानन्ति, जानन्ति इति कोविदाः। कोविदाः नाम परमात्मज्ञानिनः इत्यर्थः। तस्य कः न कुर्यात्, कुर्यात् कुर्यातां कुर्युः, कुर्याः कुर्यातं कुर्यात, कुर्यां कुर्याव कुर्याम। सुकृञ्जकरणे इति धातोः विधिलिङि अयं प्रयोगः। विधिलिङ्, कुर्यात्, को वा कुर्यात्, सर्वोऽपि करोति इत्यर्थः। कथायाः रतिः कथारतिः तां कथारतिं। रतिशब्दः स्त्रीलिङ्गे वर्तते, यतः रमु कान्तौ इति धातोः अथवा रमु क्रीडायाम् इति धातोः तिन् प्रत्यान्तः शब्दः। सर्वोऽपि तिन् प्रत्यान्तः शब्दः स्त्रीलिङ्गे एव भवति इति नियमः अस्ति। अतः रतिशब्दः स्त्रियां भवति। श्रद्धानस्य वासुदेवकथार्थनिषेवणात्। सम्प्रति एकः प्रश्नः भवद्भिः किमुच्यते, भगवतः कथारतिः अवश्यं कर्तव्या इति। परन्तु अस्माकं भगवत्कथायाम् आसक्तिरेव न जायते। शतवारं भवन्तः वदन्ति चेदपि आसक्तिः कथम् आगच्छति? अस्माकं गृहे कश्चन बालः भवति, मया अत्र पठ्यते, अहं शतवारतिः नागच्छति। तथा च भगवत्कथायां रतिः नाम आसक्तिः कथम् आगन्तुं शक्नोति, तस्य जननं कथम् इति एका शङ्का। तत्र प्रश्नः, तत्र इदमुत्तरं। महत्सेवा कर्तव्या, पुण्यतीर्थनिषेवणं कर्तव्यम्। आभ्यां भवतः शुश्रूषा जायते। शुश्रूषा नाम श्रोतुम् इच्छा।
भगवत्कथायाः श्रवणेच्छा शुश्रूषा, भोक्तुम् इच्छा बुभुक्षा, गृहीतुम् इच्छा जिगृक्षा, पातुम् इच्छा पिपासा, एवमेव ज्ञातुम् इच्छा जिज्ञासा, श्रोतुम् इच्छा शुश्रूषा। कथं शुश्रूषा जायते इति चेत् स्यान्महत्सेवया विप्राः ते विप्राः ते ब्राह्मणाः इति संबोधनं करोति। ते इत्थञ्च योगिनः ऋषयः ब्रह्मज्ञाः तेषां सेवा कर्तव्या। तेषां सेवा नाम तेषाम् आश्रमं गत्वा तेषां यज्ञयागाद्यर्थं समित्कुशाद्याहरणम्, एवं तेषां यज्ञकर्मादिषु अपेक्षितपुष्पादीनाम् आनयनं, तेषाम् कुटजस्य वा शुद्धीकरणम् इत्यादि रूपा सेवा कर्तव्या। एतादृश्या महत्सेवया, महतां ज्ञानिनां महान्तः ये वर्तन्ते तेषां सेवया नाम तेषां शुश्रूषया अस्माकं मनः शुद्धं भवति, अन्तःकरणशुद्धिर्भवति। शुद्धे अन्तःकरणे भगवत्कथायां रतिः जायते। अपि च किं कर्तव्यं? पुण्यतीर्थनिषेवणात्, पुण्यतीर्थानां नाम गंगादितीर्थानां निषेवणं नाम सेवा। नितरां सेवनं निषेवणं, निसेवनम् इति भवति। तदा नि इत्यत्र इकारः अस्ति इति कृत्वा सकारस्य षत्वं भवति। यथा सेकः सिञ्चति, अभिसिञ्चति, अभिषिञ्चति, अभिषेकः इति यथा भवति, तत्र इकारात् परतः शकारः सकारः शकारः भवति इति। इणुकोः आदेशप्रत्ययोः इति सूत्राभ्यां षत्वं भवति। अतः अत्र निषेवणम् इति भवति। सेवनं निषेवणम्। कस्य निषेवणं? पुण्यतीर्थस्य तीर्थं क्षेत्रं काशी क्षेत्रम् इत्युच्यते। श्यां नदी प्रवहति, तदा नदी संयोगात् तीर्थक्षेत्रम् इति तस्य नाम। अयोध्या तीर्थक्षेत्रं भवति। कुत इत्येतत् तत्र तीर्थं सरयूरूपतीर्थस्य तत्र सत्त्वात् अयोध्या अपि तीर्थक्षेत्रं, तीर्थसहितं क्षेत्रं तीर्थक्षेत्रं। भगवतः स्थानं क्षेत्रमित्युच्यते। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते इत्युक्तत्वात् भगवतः शरीरतुल्यं स्थानं यद् वर्तते तत्सर्वं क्षेत्रम्। तत्र तीर्थस्यापि सन्निधिः अस्ति चेत्, नाम नद्याः सन्निधिरपि अस्ति चेत् तदा तीर्थक्षेत्रम् इत्युच्यते। वाराणसी तीर्थक्षेत्रं, बदरी तीर्थक्षेत्रं, तत्र अलकनन्दायाः तीर्थक्षेत्रं। प्रयागः तत्र त्रिवेणीसङ्गमः भवति इति कृत्वा तत्र तीर्थक्षेत्रम्। एवं तिरुपति क्षेत्रं तीर्थक्षेत्रं, यतः तत्र स्वामी पुष्करिणी इति तीर्थविशेषः वर्तते, ततः तीर्थक्षेत्रम् इति तस्य नाम। एवं रीत्या तीर्थक्षेत्र तदेव पुण्यतीर्थ इति व्यवह्रियते। पुण्यानां तीर्थानां नाम गंगादीनां निषेवणात्। तत्र गंगादिपुण्यतीर्थेषु यदा स्नानं क्रियते, तत्र गत्वा देवस्य सेवादिकं क्रियते, तेन अस्माकं अंतःकरणं शुद्धं जायते। तेन च मनसि भगवतः श्रवणं कर्तव्यम् इच्छा जायते। शुश्रूषोः श्रोतुम् इच्छोः श्रद्धाधानस्य श्रद्धायुक्तस्य पुरुषस्य महत्सेवया महतां ज्ञानिनां सेवया सपर्यया तथा पुण्यतीर्थनिषेवणात् पुण्यतीर्थानां गंगादीनां निषेवणात् सम्यक् सेवनात् वासुदेवकथारतिः वासुदेवस्य कथायां रतिः स्यात् उत्पद्येत। हे विप्राः, हे ब्राह्मणाः। अत्र विप्रशब्दस्य ब्राह्मणाः इत्यर्थः। कथं? वि इत्युपसर्गपूर्वकात् पृ पालनपूर्णयोः इति धातोः अच प्रत्ययान्तः शब्दः। पृ नाम पृ पालनं नाम पूर्णम् इत्यर्थः। पूरिताः विप्राः। केन पूरिताः? विशेषेण वेदैः
पूरिताः वेदज्ञानेन पूरिताः अत यते जन्मना जायते जन्तुः संस्कारैः द्विज उच्यते वेदाभ्यासेन विप्रत्वं त्रिभिः श्रोत्रिय उच्यते इति मनुः वदति। यः जायते सः जन्तुः जननात् जन्तुः भवति। ब्राह्मणस्य पुत्रः जातश्चेत् तस्य जन्तुः इत्येव नाम। तदनन्तरं तस्य उपनयनपर्यन्तः संस्कारः जातः चेत् तदा द्विजः इति तस्य नाम भवति। उपनीतः द्विजः भवति। उपनयनानन्तरं सः वेदाभ्यासं समापितवान् चेत् तदा विप्रः भवति। विशेषेण पूरणात् विप्रः वेदाभ्यासेन युक्तः इत्यर्थः। न केवलम् एकस्य वेदस्य अध्ययनं किन्तु त्रयाणां वेदानाम् अध्ययनं सः समापितवान् चेत् तदा सः श्रोत्रियः इति उच्यते। त्रिभिः श्रोत्रिय उच्यते। अतः विप्राः नाम वेदज्ञाः इति शब्दस्य अर्थः। शुश्रूषोः अत्र उकारान्तः पुल्लिङ्गः शुश्रूषु शब्दः। श्रोतुम् इच्छुः शुश्रूषुः तस्य षष्ठी एकवचनं शुश्रूषोः। श्रद्धधानस्य श्रद्धधते इति श्रद्धदानः तस्य श्रद्धदानस्य श्रद्धदते श्रद्धत्ते इति श्रद्धदानः। श्रत् इत्युपपदपूरकं दुधान्यधारणपोषणयोः इति धातोः शानच् प्रत्ययान्तः शब्दः श्रद्धायुक्तः इत्यर्थः। वासुदेवस्य कथा वासुदेवकथा वासुदेवकथायां रतिः वासुदेवकथा रतिः इति सप्तमी तत्पुरुषसमासः। स्यात् स्यात् इति असभुवि धातोः विधिलिङ्गप्रयोगः। स्यात् स्यातां स्युः स्याः स्यातं स्यात स्यां स्यावा स्याम। लटि अस्तिस्तः सन्ति इति भवति। लिटि बभूव इत्येव भवति। लङि आसीत् आस्ताम् आसु अस्ति आसीत् आस्ताम् आसन् इति भवति। विधिलिङि स्यात् इति भवति। स्यात् नाम भवेत् इत्यर्थः। महतां सेवा महत्सेवा तया महत्सेवया विप्राः संबोधना प्रथमा विभक्तिः। पुण्यतीर्थनिषेवणात् पुण्यानि च तानि तीर्थानि च पुण्यतीर्थानि कर्मधारय समासः। पुण्यतीर्थानां निषेवणं पुण्यतीर्थनिषेवणं। तस्मात् शृण्वतां सकथां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यभद्राणि विधुनोति सुहृत्सताम्। भगवतः कथायां रतिः जाता। तदनन्तरं भगवत्कथा श्रवणे वयं निरन्तरं युक्ताः भवेम। भगवत्कथा श्रवणे यदा वयं प्रवृत्ताः तदा अस्माकं किं प्रयोजनं, भगवान् किम् अनुगृह्णाति इति चेत् सकथां शृण्वतां पुण्यश्रवणकीर्तनः कृष्णः हृद्यन्तस्थः सतां सुहृत् सर्वाणि अभद्राणि विधुनोति। यदा वयं भगवतः कथाश्रवणे निरन्तरम् अभियुक्ताः भवेम तदा भगवान् अस्माकं सर्वाणि अभद्राणि नाशयति। भद्रं नाम मङ्गलं। श्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभं भावुकं भविकं भव्यम् इति अमरकोशः। तथा च श्वः श्रेयसं शुभं भद्रं कल्याणं मङ्गलं शुभम् इत्यादि मङ्गलं वस्तु। अभद्रं नाम अमङ्गलम् अकल्याणं कल्याणविरोधि। अभद्राणि विधुनोति नाम अमङ्गलं सर्वं नाशयति। विधुनोति इत्यस्य कोऽर्थः धूङ् कम्पने इति धातु। धुनोति नाम कम्पयति। यथा एकस्मिन् वस्त्रे अत्र धूलिका अस्ति चेत् एवं क्रियते खलु, इदमेव विधूननम् इत्युच्यते। तस्य झाटनं तस्य कम्पनं एवं रीत्या करणम्। एतेन तु तत्र विद्यमानाः धूलिकाः दूरम् अपसरन्ति। तादृशविधूननं नाम दूरीकरणम् अपाकरणं। किम् अपाकरोति? अस्माकम् अभद्राणि विधुनोति। कस्य अभद्राणि विधुनोति? शृण्वतां स्वकथां स्वस्य श्रीकृष्णस्य स्वस्य कथां तस्य माहात्म्य कथां ये शृण्वन्ति तेषां शृण्वतां सः पुण्यश्रवणकीर्तनः विष्णुः
हृद्यन्तस्थः सन् हृदयान्तरस्थितः सन् अभद्राणि विधुनोति। अत्र कृष्णस्य विशेषणानि कानिचन सन्ति। पुण्यश्रवणकीर्तनः इति कृष्णस्य विशेषणम्। पुण्यश्रवणकीर्तनः इत्यस्य कोऽर्थः? यस्य श्रवणं यस्य च कीर्तनम् अस्मासु पुण्यं सम्पादयति सः इत्यर्थः। कृष्णस्य कथायाः श्रवणम् एवं कृष्णस्य विषये कीर्तनम् अथवा कृष्णस्य नाम्नः कीर्तनम् एतत् अस्मासु पुण्यं सम्पादयति। तथा च विग्रहवाक्यं कथम्? पुण्यसम्पादकं श्रवणं कीर्तनं च यस्य सः पुण्यश्रवणकीर्तनं। नाम यस्य श्रवणं यस्य च कीर्तनं पुण्यसम्पादकं भवति सः पुण्यश्रवणकीर्तनः इति तस्य नाम। सः कृष्णः। तस्य कृष्णः इति नाम कुतः? करिष्यति इति कृष्णः। अस्माकं मनसः आकर्षकः अस्मान् करिष्यति। यथा वा अयस्कान्तः अयसां कर्षणं करोति, यथा वा भूः उपरि वृक्षे विद्यमानानां फलानां कर्षणं करोति, तत्र ग्राविटेशन् पवर् अस्ति, कर्षणशक्तिः आकर्षणशक्तिरस्ति। तद्वद् भगवती भक्तानाम् आकर्षणशक्तिरस्ति। अतः कर्षति इति कृष्णः। भक्तानाम् आकर्षणकरणात् भगवान् कृष्णः। न केवलं सः अस्मान् भक्तान् आकर्षति, न केवलं गोपिकास्त्रियः आकर्षति, न केवलं नारदादि ऋषिजनान् आकर्षति, अपि तु ये कृष्णकथां शृण्वन्ति तान् सर्वानपि आकर्षति इति कृष्णः। अतः कृष्णः पुण्यश्रवणकीर्तनः स्वकथां शृण्वतां, स्वस्य कथां ये शृण्वन्ति तादृशानां हृद्यन्तस्थः, तेषां हृदये अन्तः स्थितः सन्, हृदयान्तस्थितः सन् अभद्राणि विधुनोति। कृष्णस्य अपरं विशेषणं सतां सुहृत्। सः कृष्णः कीदृशः? सज्जनानां सुहृत्, सुहृत् मित्रं, स्नेहयुतः, सज्जनेषु सौहार्दं प्रकटयति सः। अत्र शृण्वताम् इति षष्ठी बहुवचनं। शृणोति, शृणुतः, शृण्वन्ति इति धातुः। शृणोति इति शृण्वन्तः, शृण्वन्ति इति शृण्वन्तः, तेषां शृण्वताम् इति शत्रुप्रत्ययान्तः शब्दः। स्वस्य कथा स्वकथा, तां स्वकथा। कृष्णः करिष्यति सर्वम् इति कृष्णः। पुण्यश्रवणकीर्तनः, पुण्यजनकं श्रवणं कीर्तनं च यस्य सः पुण्यश्रवणकीर्तनः। हृद्यन्तस्थः, हृदे हृदः, हृदि इति अपरः शब्दः, अन्तस्थः इति अपरः अर्थः शब्दः। हृदि इति तु हृत्शब्दस्य सप्तमी विभक्ति एकवचनं। हृत् हृदि, हृन्दि, हृत् हृदि, हृन्दि, हृदा, हृदे, हृद्भ्यां, हृद्यः, हृदः, हृदि, अन्तः तिष्ठति इति अन्तस्थः। अन्तः प्रवेशं कृत्वा अभद्राणि, भद्राणि न भवन्ति इति अभद्राणि, तानि अभद्राणि विधुनोति। धुनोति, धुनुतः, धुन्वन्ति। वि इत्युपसर्गपूर्वकात् धूं कम्पने इति धातोः लट्। सुहृत्, सुहृत्, सुहृदौ, सुहृदः इति सुहृत् शब्दः। सतां, सन्, सन्तौ, सन्तः इति शब्दः। सतः, सतोः, सताम् इति तकारान्तः सत् शब्दः। असभुवि इति धातोः शत्रुप्रत्ययान्तः शब्दः। अयं सत् शब्दः अस्ति इत्यर्थम् अपि वक्ति, एवं साधुत्वमपि वक्ति। सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते। अतः साधुभावः नाम सज्जनाः, सतां नाम सज्जनानां सुहृत् मित्रं कृष्णः, श्रीकृष्णः। सः हृद्यन्तस्थः सन्, हृदि अन्तः स्थितः सन् येषां सर्वेषाम् अभद्राणि विधुनोति, नाशयति। अत्र स्थापयामः। कृष्णार्पणम्। धन्यवादः। विप्रशब्दस्य लक्षणं पुनरपि वदतु। विप्र पुरा इति उपसर्गधातुः पालनपूर्णयोः इति धातुः। तस्य पूरणम् इत्यर्थः। पूरणं नाम पूर्तिकरणम् इत्यर्थः। विशेषेण पूरणाद् विप्राः, येषु इदानीं पात्रमस्ति, पात्रे जलं पूर्यते, अस्माभिः पूर्णं पूर्यते,
तद्वत् अस्मिन् पुरुषे वेदाभ्यासस्य पूरणं जातं चेत् वेदशास्त्रस्य पूरणं जातं चेत् तदा सः विप्रः इति भवति। तदेव उक्तं स्मृतिग्रन्थे जन्मना जायते जन्तुः संस्कारात् द्विजः उच्यते। संस्कारो नाम उपनयन संस्कारात् द्विजः उच्यते। तदनन्तरं वेदाभ्यासेन विप्रत्वं, यदा वेदाभ्यासः क्रियते तदा सः विप्रः भवति। त्रिभिः श्रोत्रिय उच्यते। त्रिभिः नाम ऋग्वेद यजुर्वेद सामवेदाख्य वेदत्रयाध्ययनेन सः श्रोत्रियः भवति। अतः सर्वे विप्राः न श्रोत्रियाः, सर्वे द्विजाः न विप्राः, सर्वोऽपि जन्तुः न द्विजः। अतः जननात् जन्तुः अथवा शूद्रः, तदनन्तरं संस्कारैः द्विजत्वं, तदनन्तरं वेदाभ्यासेन विप्रः भवति, तदनन्तरं वेदत्रयस्य अभ्यासेन सः श्रोत्रियः भवति। धन्यवादः। धन्यवादः। नमस्ते।